इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका सुषमा कुमारी। आदौ मुख्यवार्ताः। न्यायमूर्तिः सूर्यकान्तः अद्य भारतस्य 53तमीय न्यायाधीशत्वेन शपथवचनम् अंगीकृतवान्। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य न्यायमूर्तये सूर्यकान्ताय पदगोपनीयतायाः शपथविधा स्वीकारितवती। राष्ट्रिय महिला आयोगेन संकटग्रस्त महिलाभ्यः त्वरित अधिकं सुलभ सहायतार्थं सुनिश्चेतुं नूतन निशुल्क सहायता दूरभाष संख्या 144490 इति प्रारब्धम्। नौसेनायाम् अद्य मुम्बई स्थित नौसेना पनडुब्बी रोधी माहे एतस्यां श्रेण्यां प्रथम स्वदेशी युद्धपोतस्य INS माहे इत्यस्य जलावतरणं जातम्। भारतीय चलच्चित्रस्य वरिष्ठाभिनेता धर्मेन्द्रः अद्य प्रातः दिवंगतः। राष्ट्रपतिः, उपराष्ट्रपतिः तथा प्रधानमन्त्री नरेन्द्र मोदी च अभिनेतुः धर्मेन्द्रस्य निधने शोकं प्रकटितवन्तः। अपि च स्टैण्डर्ड एण्ड पुअर्स इत्यनया संस्थया वैश्विक मूल्यांकने वर्तमान वित्तीय वर्षे भारतस्य अर्थव्यवस्थायाः वृद्धिः 5.6% उल्लिखितम्। अपि च शूटिंग स्पर्धायाम् अद्य प्राञ्जलि प्रशान्त धूमल इत्यनया टोक्यो नगरे आयोजिते 25तमे डेफ लिम्पिक्स प्रतियोगितायां स्वर्ण पदकं विजितवती। अथ वार्ताः विस्तरेण। न्यायमूर्तिः सूर्यकान्तः अद्य भारतस्य 53तमीय न्यायाधीशत्वेन शपथवचनम् अंगीकृतवान्। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य राष्ट्रपति भवने न्यायमूर्तये सूर्यकान्ताय पदगोपनीयतायाः शपथविधा स्वीकारितवती। न्यायमूर्तिना सूर्यकान्तेन न्यायमूर्तेः BR गवई वर्यस्य स्थानं स्वीकृतम्। शपथ ग्रहण कार्यक्रमे अस्मिन् उपराष्ट्रपतिः CP राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी, लोकसभा अध्यक्षः ओम बिरला, केन्द्रीय मन्त्री अमित शाहः, राजनाथ सिंहः, JP नड्डा, अन्य गणमान्य जनाः उपस्थिताः आसन्। मैं सूर्यकांत, जो भारत के उच्चतम न्यायालय का मुख्य न्यायमूर्ति नियुक्त हुआ हूँ, जो भारत के उच्चतम न्यायालय का मुख्य न्यायमूर्ति नियुक्त हुआ हूँ, ईश्वर की शपथ लेता हूँ कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा तथा मैं सम्यक प्रकार से और श्रद्धा पूर्वक तथा अपनी पूरी योग्यता, ज्ञान और विवेक से अपने पद के कर्तव्यों का भय या पक्षपात, अनुराग या द्वेष के बिना पालन करूंगा तथा मैं संविधान और विधियों की मर्यादा बनाए रखूंगा। न्यायमूर्तिः सूर्यकान्तः 62-तमे वर्षे हिसार हरियाणायां जन्म लब्धवान्। 84-तमे वर्षे हिसार जनपदे सूर्यकान्तः न्यायस्य यात्रा प्रारब्धवान्। मई मासे 19-2000तमे वर्षे असौ सर्वोच्च न्यायालयस्य न्यायाधीशपदम् अलङ्कृतवान्। भारतस्य मुख्य न्यायाधीशरूपेण न्यायमूर्तेः सूर्यकान्तस्य कार्यकालः 15 मासात्मको भविष्यति। राष्ट्रिय महिला आयोगेन संकटग्रस्त महिलाभ्यः त्वरित अधिकं सुलभ सहायतार्थं सुनिश्चेतुं नूतन निशुल्क सहायता दूरभाष संख्या 144490 इति प्रारब्धम्। एकस्मिन् वक्तव्ये आयोगः प्रतिपादितवान् यत् एषा निशुल्क सहायता दूरभाष संख्या आयोगस्य साम्प्रतिकी संख्यातः सम्पृक्ता अस्ति। एषा संख्या हिंसा उत्पीडितानां महिलानां कृते प्रसारिता अस्ति। नौसेनायाम् अद्य मुम्बई स्थित नौसेना पनडुब्बी रोधी माहे एतस्यां श्रेण्यां प्रथम स्वदेशी युद्धपोतस्य INS माहे इत्यस्य जलावतरणं जातम्। सेनाध्यक्षेण जनरल उपेन्द्र द्विवेदिना समारोहस्य अस्य अध्यक्षता निर्व्यूढा। एषः जलोपयोगी स्वदेशी युद्धपोतः वर्तते।
अस्य निर्माणं कोचीन शिपयार्ड लिमिटेड इत्यनेन कृतमस्ति। एषः आत्मनिर्भर पदक्षेपस्य अन्तर्गते पोत निर्माण तन्त्रे भारतस्य विवर्धित क्षमतायाः प्रतीको विद्यते। युद्धपोते अस्मिन् 80+ स्वदेशी सामग्री प्रयुक्तास्ति। आत्मनिर्भर भारतस्य अयं पदक्षेपः प्रशंसनीयो विद्यते। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय चलचित्रस्य अत्यन्तं प्रियाभिनेत्रीषु अन्यतमः वरिष्ठाभिनेता धर्मेन्द्रः अद्य प्रातः 79 वयसि मुम्बई निवासस्थाने दिवंगतः। सुप्रसिद्धः अभिनेता तथा संसदः पूर्वसदस्यः यः स्वास्थ्य समस्याभिः पीडितः आसीत् तथा अस्य मासस्य आरम्भे ब्रीच कैंडी चिकित्सालये प्रवेशितः आसीत्, सः 6 अपि अधिकानि अविस्मरणीयानि दशकानि यावत् विस्तृतं परम्परां त्यक्तवान्। अस्याः वार्तायाः पुष्टिं कुर्वन् भावपूर्णायाम् इंस्टाग्राम इति सामाजिक अन्तर्जालीये सन्देशे चलचित्र निर्देशक निर्माता च करण जोहरः धर्मेन्द्रस्य निधनम् एकस्य युगस्य समाप्तिः इति वर्णितवान्। प्रेम्णा बॉलीवुड इत्यस्य हीमैन तथा धरमपाजी इति नाम्ना ख्यातः धर्मेन्द्रः तादृशः जनः आसीत् येन आगामि सन्ततिभ्यः अभिनेतुः शब्दं पुनः परिभाषितवान्। श्री धर्मेन्द्रः 6धिक-ऊनविंशतिशततमे वर्षे चलचित्र जगति पदार्पणं कृतवान्। तस्य बहुमुखी प्रतिभायाः कारणात् शीघ्रमेव सः सुपरस्टारः अभवत्। तेन स्वकीय जीवने 300तोऽप्यधिकेषु चलचित्रेषु कार्याणि कृतानि। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः तथा प्रधानमन्त्री नरेन्द्र मोदी च वरिष्ठस्य अभिनेतुः पद्मभूषण पुरस्कारेण सम्मानितस्य धर्मेन्द्रवर्यस्य निधने शोकं प्रकटितवन्तः। सामाजिक अन्तर्जालीय सन्देशे राष्ट्रपतिः मुर्मुः अवदत् यत् वरिष्ठस्य अभिनेतुः मृत्युः भारतीय चलचित्रस्य महती क्षतिः अस्ति इति। प्रधानमन्त्रिणा धर्मेन्द्रवर्यं प्रतीयमानं चलचित्र व्यक्तित्वं विलक्षणाभिनेतारूपेण च वर्णितम्, येन प्रत्येकस्मिन् पात्रे मनोहारितां गभीरतां च आनीतम्। प्रधानमन्त्री अवदत् यत् धर्मेन्द्रवर्यस्य वैविध्यपूर्णम् अभिनयं कोटिशः जनेषु प्रतिध्वनितमासीत्। केन्द्रीय मन्त्री अमित शाहः, राजनाथ सिंहः, अश्विनी वैष्णवः च अभिनेतुः मृत्युौ शोकं प्रकटितवन्तः। प्रधानमन्त्री नरेन्द्र मोदी श्वः उत्तरप्रदेशे अयोध्यायां श्रीराम जन्मभूमि मन्दिरं प्रति प्रस्थास्यति। श्री मोदी तत्र 7 मन्दिरं गमिष्यति, यत्र महर्षिः वसिष्ठः, महर्षिः विश्वामित्रः, देवी अहिल्या, निषादराज माता शबरी च सर्वेषां मन्दिराणि सन्ति। ततः श्री मोदी शेषावतार मन्दिरस्य दर्शनं करिष्यति। प्रधानमन्त्री माता अन्नपूर्णा मन्दिरमपि गमिष्यति। ततः असौ राममन्दिरे गर्भगृहे दर्शन पूजार्चनां विधास्यति। श्री मोदी अयोध्यायां श्रीराम जन्मभूमि मन्दिरस्य शिखिरे औपचारिक रूपेण ध्वजम् उत्तोलयिष्यति। केन्द्रीय मन्त्री किरेन रिजिजू वर्यः अद्य भूटान देशस्य प्रधानमन्त्रिणा शेरिंग टोब्गे इत्यनेन सह मिलितवान्। सामाजिक अन्तर्जालीय सन्देशे प्रधानमन्त्रिणा उक्तं यत् उभयोः वार्तालापं भारत भूटान मैत्री गहनता, उभयोः देशयोः मूल्यानि च प्रतिबिम्बयन्ति। श्री रिजिजुः अवदत् यत् भूटान देशस्य पवित्र बुद्ध अवशेषान् प्रति श्रद्धा द्वयोः देशयोः जनानां मध्ये सौहार्दं सम्बन्धं च निरन्तरं प्रेरयति। स्टैण्डर्ड एण्ड पुअर्स इत्यनया संस्थया वैश्विक मूल्याङ्कने सम्भावना प्रकटिता यत् वर्तमान वित्तीय वर्षे भारतस्य अर्थव्यवस्थायाः वृद्धिः 5.6% भविष्यति इति वार्ताः।